ओम अश्वमेधे द्वितीयोऽध्यायः ओम नमः परमात्मने श्रीगुरुभ्यो नमः हरिः ओम प्रजापतिरश्वमेधमसृजत सोऽस्मात् सृष्टोपा अक्रामत् तमष्टादशिभिरनुप्रायुङ्क्ता तमा आप्नोत् तमाप्त्वाष्टादशिभिरवारुन्धा यदष्टादशिन आलभ्यन्ते यज्ञमेव तैराप्त्वा यजमानो वरुन्धे संवत्सरस्य वा एषा प्रतिमा यदष्टादशिनः द्वादशमासाः पञ्चर्तवः संवत्सरोऽष्टादशः यदष्टादशिन आलभ्यन्ते संवत्सरमेव तैराप्त्वा यजमानो वरुन्धे अग्निष्ठे एन्यान् पशूनुपाकरोति इतरेषु यूपेष्वष्टादशिनो जामित्वाय नव नवालभ्यन्ते सवीर्यत्वाय यदारण्यैः सग् स्थापयेत् व्यवस्येतां पिता पुत्रौ व्यध्वानक्रामेयुः विदूरं ग्रामयोर्ग्रामान्तौ स्यातां ऋक्षीका आः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वा जायेरन् तदाहुः अपशवो वा एते यदारण्याः यदारण्यैः सग्स्थापयेत् क्षिप्रे यजमानमरण्यं मृतगुं हरेयुः अरण्यायतना ह्यारण्याः पशव इति यत्पशून्नालभेत अनवरुद्धा अस्य पशवस्युः यत्पर्यग्निकृतानुत्सृजेत् यज्ञवेशसङ्कुर्यात् यत्पशूनालभते तेनैव पशूनवरुन्धे यत्पर्यग्निकृतानुत्सृजत्ययज्ञवेशसाय अवरुद्धा अस्य पशवो भवन्ति न यज्ञवेशसं भवति न यजमानमरण्यं मृतगुं हरन्ति ग्राम्यै सग्स्थापयति एते वै पशवः क्षेमो नाम संपिता पुत्रावस्यतः समध्वानक्रामन्ति समन्तिकं ग्रामयोर्ग्रामान्तौ भवतः नर्क्षीका अपुरुषव्याघ्रा परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वा जायन्ते प्रजापतिरकामयतोभौ लोकावरुन्धीयेति स एतानुभयान् पशून पश्यत् ग्राम्यागुश्चारण्यागुश्च तानालभता तैर्वै स उभौ लोकाववारुन्धा ग्राम्यैरेव पशुभिरिमल्लोकमवारुन्धा आरण्यैरमुं यद्ग्राम्यान् पशूनालभते इममेव तैरलोकमवरुन्धे यदारण्यान् अमुन्तैः अनवरुद्धो वा एतस्य संवत्सर इत्याहुः य इत इतश्चातुर्मास्यानि संवत्सरं प्रयुङ्क्त इति एतावान् वै संवत्सरः यच्चातुर्मास्यानि यदेते चातुर्मास्याः पशव आलभ्यन्ते प्रत्यक्षमेव तैः संवत्सरं यजमानो वरुन्धे इवा एष प्रजया पशुभिर्हृध्यते यः संवत्सरं प्रयुङ्क्ते संवत्सरः सुवर्गो लोकः सुवर्गं तु लोकन्नापराध्नोति प्रजा वै पशव एकादशिनी यदेत ऐकादशिनाः पशव आलभ्यन्ते साक्षादेव प्रजां पशून् यजमानो वरुन्धे प्रजापतिर्विराजमसृजत सा सृष्टाश्वमेधं प्राविशत् तान् दशिभिरनुप्रायुङ्क्ता तामा आप्नोत् तामाप्त्वा दशिभिरवारुन्धा यद्दशिन आलभ्यन्ते विराजमेव तैराप्त्वा यजमानो वरुन्धे एकादश दशत आलभ्यन्ते एकादशाक्षरा तृष्टुप्
क्षत्रैष्टुभा पशव पशूने वरुंधे वैश्वदेव वा अश्व नानादेवत्या अपशवो भवन्ति अश्वस्य सर्वत्वाया नानारूपा भवन्ति तस्मान् नानारूपा पशवः बहुरूपा भवन्ति तस्माद् बहुरूपा पशवः समृद्ध्यै अस्मै वै लोकाय ग्राम्या पशव आलभ्यन्ते अमुष्मा आरण्याः यत् ग्राम्यान् पशूना लभते इममेव तैर्लोकमवरुन्धे यदारण्यान् अमुन्तैः उभयान् पशूना लभते ग्राम्यागुश्चारण्यागुश्च उभयोर्लोकयोरवरुध्यै उभयान् पशूना लभते ग्राम्यागुश्चारण्यागुश्च उभयस्यान्नाद्यस्यावरुध्यै उभयान् पशूना लभते ग्राम्यागुश्चारण्यागुश्च उभयेषां पशूनामवरुध्यै त्रयस्त्रयो भवन्ति त्रय इमे लोकाः येषां लोकानामाप्त्यै ब्रह्मवादिनो वदन्ति कस्मात् सत्यात् अस्मिन् लोके बहवः कामा इति यत्समानीभ्यो देवताभ्योऽन्येऽन्ये पशव आलभ्यन्ते अस्मिन्नेव तल्लोके कामान् दधाति तस्मादस्मिल्लोके बहवः कामाः त्रयाणां त्रयाणागुंसः वपाजुहोति त्र्यावृतो वै देवाः त्र्यावृत इमे लोकाः येषाल्लोकानामाप्त्यै येषाल्लोकानां कृत्यै पर्यग्निकृतानारण्यानुत्सृजन्त्यहिगुंसायै युञ्जन्ति ब्रध्नमित्याह असौ वा आदित्यो ब्रध्नः आदित्यमेवास्मै युनक्ति अरुषमित्याह अग्निर्वा अरुषः अग्निमेवास्मै युनक्ति चरन्तमित्याह वायुर्वै चरन् वायुमेवास्मै युनक्ति परितस्थुष इत्याह इमे वै लोकाः परितस्थुषः इमानेवास्मै लोकान्युनक्ति रोचन्ते रोचनादिवीत्याह नक्षत्राणि वै रोचनादिवि नक्षत्राण्येवास्मै रोचयति युञ्जन्त्यस्य काम्येत्याह कामानेवास्मै युनक्ति हरिविपक्षसेत्याह इमे वै हरिविपक्षसा इमे एवास्मै युनक्ति शोणाधृष्णो नृवाहसेत्याह अहोरात्रे वै नृवाहसा अहोरात्रे एवास्मै युनक्ति एता एवास्मै देवता युनक्ति सुवर्गस्य लोकस्य समष्ट्यै केतुं कृण्वन्न केतव इति ध्वजं प्रतिमुञ्चति यश एवै नगुम्राज्ञां गमयति जीमूतस्येव भवति प्रतीकमित्याह यथा यजुरेवै तत् एते पन्था नः सवितः पूर्व्यास इत्यध्वर्युर्यजमानं वाचयत्यभिजित्यै परा वा एतस्य यज्ञ एति यस्य पशुरूपाकृतोऽन्यत्र वेद्या एति एतग्गुस्तोतरेतेन पथा पुनरश्वमावर्तयासि न इत्याह वायुर्वै स्तोता वायुमेवास्य परस्तात् तथात्यावृत्यै यथा वै हविषो गृहीतस्य स्कन्दति एवं वा एतदश्वस्य स्कन्दति यदस्योपाकृतस्य लोमा निशीयन्ते यद्वालेषु काचानावयन्ति लोमा अन्येवास्य तत्संभरन्ति भूर्भुवः सुवरिति प्राजापत्याभिरावयन्ति प्राजापत्यो वा अश्वः
स्वयैवैनं देवतया समर्थयन्ति भूरिति महिषी भुव इति भावाता सुवरिति परिवृक्ति येषां लोकानामभिजित्यै हिरण्यया काचा भवन्ति ज्योतिर्वै हिरण्यं राष्ट्रमश्वमेधः ज्योतिश्चैवास्मै राष्ट्रञ्च समीची दधाति सहस्रं भवन्ति सहस्रसम्मितः सुवर्गो लोकः सुवर्गस्य लोकस्याभिजित्यै अपवा एतस्मात्तेज इन्द्रियं पशवश्रीक्रामन्ति यो अश्वमेधेन यजते वसवस्त्वाञ्जन्तु गायत्रेण छन्दसेति महिष्यभ्यनक्ति तेजो वा आज्यं तेजो गायत्री तेजसैवास्मै तेजो वरुन्धे रुद्रास्त्वाञ्जन्तु त्रैष्टुभेन छन्दसेति भावाता तेजो वा आज्यम् इन्द्रियं तृष्टुप् तेजसैवास्मा इन्द्रियमवरुन्धे आदित्यास्त्वाञ्जन्तु जागतेन छन्दसेति परिवृक्ति तेजो वा आज्यम् पशवो जगति तेजसैवास्मै पशूनवरुन्धे पत्नयोऽभ्यञ्जन्ति श्रिया वा एतद्रूपं यत्पत्नयः श्रियमेवास्मिन् तद्दधति नास्मात्तेज इन्द्रियं पशवः श्रीरपक्रामन्ति लाजीञ्छाजीन् यशो ममागुम् इत्यतिरिक्तमन्नमश्वायोपाहरन्ति प्रजामेवान्नादीं कुर्वते एतद्देवा अन्नमत्ते तदन्नमद्धि प्रजापत इत्याह प्रजायामेवान्नाद्यं दधते यदि नावजिघ्रेत् अग्निः पशुरासीदित्यवघ्रापयेत् अवहैव जिघ्रति आक्रान्वाजीक्रमैरत्यक्रमीद्वाजीद्यौस्ते पृष्टं पृथिवी सधस्तमित्यश्वमनुमन्त्रयते येषाल्लोकानामभिजित्यै समिद्धो अञ्जन्कुदरं मतीनामित्यश्वस्याप्रियो भवन्ति सरूपत्वाय तेजसा वा एष ब्रह्मवर्चसेन व्युध्यते यो अश्वमेधेन यजते होता च ब्रह्मा च ब्रह्मोद्यं वदतः तेजसा चैवैनं ब्रह्मवर्चसेन च समर्थयतः दक्षिणतो ब्रह्मा भवति दक्षिणत आयतनो वै ब्रह्मा बार्हस्पत्यो वै ब्रह्मा ब्रह्मवर्चसमेवास्य दक्षिणतो दधाति तस्माद्दक्षिणोऽर्धो ब्रह्मवर्चसितरः उत्तरतो होता भवति उत्तरत आयतनो वै होता आग्नेयो वै होता तेजो वा अग्निः तेज एवास्योत्तरतो दधाति तस्मादुत्तरोऽर्धस्तेजस्वितरः यूपमभितो वदतः यजमानदेवत्यो वै यूपः यजमानमेव तेजसा च ब्रह्मवर्चसेन च समर्थयतः किग्स्विदासीत् पूर्वचित्तिरित्याह द्यौर्वै वृष्टिपूर्वचित्तिः दिवमेव वृष्टिमवरुन्धे किग्स्विदासीत् बृहद्वय इत्याह अश्वो वै बृहद्वयः अश्वमेवावरुन्धे किग्स्विदासीत् पिशङ्गिलेत्याह रात्रिर्वै पिशङ्गिला रात्रिमेवावरुन्धे किग्स्विदासीत् पिलिप्पिलेत्याह श्रीर्वै पिलिप्पिला अन्नाद्यमेवावरुन्धे कस्विदे काकी चरतीत्याह असौ वा आदित्य ये काकी चरति तेज एवावरुन्धे कौ स्विज्जायते पुनरित्याह चन्द्रमा वै जायते पुनः आयुरेवावरुन्धे किग्गुस्विद्धिमस्य भेषजमित्याह अग्निर्वै हिमस्य भेषजम् ब्रह्मवर्चसमेवावरुन्धे किग्गुस्विदावपनं महदित्याह अयं वै लोक आवपनं महत्
अस्मिन्नेव लोके प्रतितिष्ठति पृच्छामि त्वा परमन्तं पृथिव्या इत्याह वेदिर्वै परोऽन्तः पृथिव्याः वेदिमेवावरुन्धे पृच्छामि त्वा भुवनस्य नाभिमित्याह यज्ञो वै भुवनस्य नाभिः यज्ञमेवावरुन्धे पृच्छामि त्वा वृष्णो अश्वस्य रेत इत्याह सोमो वै वृष्णो अश्वस्य रेतः सोमपीठमेवावरुन्धे पृच्छामि वाचः परमं व्योमेत्याह ब्रह्म वै वाचः परमं व्योम ब्रह्मवर्चसमेवावरुन्धे अपवा ये तस्मात् प्राणाक्रामन्ति यो अश्वमेधे न यजते प्राणाय स्वाहा अव्यानाय स्वाहेति संज्ञप्यमान आहुतिर्जुहोति प्राणानेवास्मिन् दधाति नास्मात् प्राणा अपक्रामन्ति अवन्ति स्थावन्ति स्त्वावन्तु प्रियन्त्वा अप्रियाणाम् वरिशिष्टमाप्यानाम् निधीनां त्वा निधिपतिगुं हवामहेव सोममेत्याह अपैवास्मै तद्ध्नुवते अतो धुवन्त्येवैनम् अतोऽन्येवास्मै इह्नुवते त्रिपर्यन्ति त्रिय इमे लोकाः येभ्य एवैनल्लोकेभ्यो धुवते त्रिपुनः पर्यन्ति षट् सम्पद्यन्ते षड्वा ऋतवः ऋतुभिरेवैनं धुवते अपवा एतेभ्यः प्राणाक्रामन्ति ये यज्ञे धुवनं तन्वते नवकृत्वपर्यन्ति नव वै पुरुषे प्राणाः प्राणानेवात्मन् दधते नैभ्यः प्राणा अपक्रामन्ति अम्बे अम्बाल्यम्बिक इति पत्नी मुदा नयति अह्वतैवैनाम् सुभगे काम्पीलवासिनीत्याह तप एवैनामुपनयति सुवर्गे लोके सम्प्रोन्वाथामित्याह सुवर्गमेवैनाम् लोकं गमयति आहमजानि गर्भधमा त्वमजासि गर्भधमित्याह प्रजा वै पशवो गर्भः प्रजामेव पशूनात्मन् धत्ते देवा वा अश्वमेधे पवमाने सुवर्गं लोकन्न प्राजानन् तमश्वप्राजानात् यत्सूचीभिरसि पथान् कल्पयन्ति सुवर्गस्य लोकस्य प्रज्ञा आत्यै गायत्री त्रिष्टुब्जगतीत्याह यथा यजुरेवै तत् त्रय्यः सूच्यो भवन्ति अयस्मय्यो रजता हरिण्यः अस्य वै लोकस्य रूपमयस्मय्यः अन्तरिक्षस्य रजताः दिवो हरिण्यः दिशो वा अयस्मय्यः अवान्तरदिशा रजताः ऊर्ध्वा हरिण्यः दिश एवास्मै कल्पयति कस्त्वा आच्छति कस्त्वा विशास्तीत्याहा हिगुंसायै अपवा एतस्माच्छ्रीराष्ट्रं क्रामति यो अश्वमेधे न यजते ऊर्ध्वा मे नामुच्छ्रयतामित्याह श्रीर्वै राष्ट्रमश्वमेधः श्रियमेवास्मै राष्ट्रमूर्ध्वम् मुच्छ्रयति वेणुभारं गिरा विवेत्याह राष्ट्रं वै भारः राष्ट्रमेवास्मै पर्यूहति अथा अस्या मध्यमेधतामित्याह श्रीर्वै राष्ट्रस्य मध्यम् श्रियमेवावरुन्धे शीते वाते पुनन्निवेत्याह क्षेमो वै राष्ट्रश्च शीतो वातः क्षेममेवावरुन्धे यद्धरिणी यवमत्तीत्याह विड्वै हरिणी राष्ट्रञ्यवः विशञ्चैवास्मै राष्ट्रञ्च समीची दधाति न पुष्टं पशुमन्यत इत्याह तस्माद्राजा पशून्न पुष्यति शूद्रा यदर्यजा रानपोषाय धनायतीत्याह तस्माद्वैषी पुत्रन्नाभिषिञ्चन्ते यय्यकाशकुन्तिकेत्याह विड्वैषकुन्तिका राष्ट्रमश्वमेधः
विशञ्चैवास्मै राष्ट्रञ्च समीचि दधाति आहलमिति सर्पतीत्याह तस्माद्राष्ट्राय विशः सर्पन्ति आहतं गभेपस इत्याह विड्वैगवः राष्ट्रं पसः राष्ट्रमेव विश्याहन्ति तस्माद्राष्ट्रं विषं घातुकम् माता च ते पिता च त इत्याह इयं वै माता असौ पिता आभ्यामेवैनं परिददाति अग्रं वृक्षस्य रोहत इत्याह श्रीर्वै वृक्षस्याग्रं श्रियमेवावरुन्धे प्रसुलामीति ते पिता गभे मुष्टिमतगं स यदित्याह विड्वै गभः राष्ट्रं मुष्टिः राष्ट्रमेव विश्याहन्ति तस्माद्राष्ट्रं विशङ्घातुकम् अपवा एतेभ्यः प्राणाक्रामन्ति ये यज्ञे पूतं वदन्ति दधिक्राविण्णो अकारिषमिति सुरभिमती मृचं वदन्ति प्राणा वै सुरभयः प्राणानेवात्मन् दधते नैभ्य प्राणा अपक्रामन्ति आपौहिष्टामयो भुव इत्यद्भिर्मा अर्जयन्ते आपो वै सर्वा देवता आह देवताभिरेवात्मानं पवयन्ते प्रजापति प्रजा सृष्ट्वा प्रेणानुप्राविशत् ताभ्यः पुनः सम्भवितुं नाशक्नोत् सोऽब्रवीत् रुध्नवदित्सः यो मे तः पुनः सम्भरदिति तन्देवा अश्वमेधेनैव समभरन् ततो वै त आर्ध्नुवन् यो अश्वमेधेन यजते प्रजापतिमेव सम्भरत्रुध्नोति पुरुषमालभते वैराजो वै पुरुषः विराजमेवालभते अथो अन्नं वै विराट् अन्नमेवावरुन्धे अश्वमालभते प्राजापत्यो वा अश्वः प्रजापतिमेवालभते अथो श्रीर्वा एकशफं श्रियमेवावरुन्धे गामालभते यज्ञो वै गौः यज्ञमेवालभते अथो अन्नं वै गौः अन्नमेवावरुन्धे अजावी आलभते भूम्ने अथो पुष्टिर्वै भूमा पुष्टिमेवावरुन्धे पर्यग्निकृतं पुरुषञ्चारण्यागुश्चोत्सृजन्त्यहिगुंसायै उभौ वा एतौ पशु आलभ्येते यश्चावमो यश्च परमः ते एस्योभये यज्ञे बद्धाः अभीष्टा अभिप्रीताः अभिजिता अभिहुता भवन्ति नैनं दङ्क्ष्णवः पशवो यज्ञे बद्धाः अभीष्टा अभिप्रीताः अभिजिता अभिहुता हि गुंसन्ति यो अश्वमेधेन यजते य उचैनमेवं वेदा प्रथमेन वा एष स्तोमेन राध्वा चतुष्टो मेन कृतेनाया नामुत्तरे हन्ने एकविगुंशे प्रतिष्ठायां प्रतितिष्ठति एकविगुंशात् प्रतिष्ठाया ऋतो नन्वारोहति ऋतवो वै पृष्ठानि ऋतवः संवत्सरः ऋतुष्वेव संवत्सरे प्रतिष्ठाया देवता अभ्यारोहति शक्वरयः पृष्टं भवन्त्यन्यदन् यच्छन्दः अन्ये एन्येवा एते पशव आलभ्यन्ते उतेव ग्राम्याः उतेवारण्याः अहरेव रूपेण समर्थयति अथो अह्न एवैष बलिर्ह्रियते तदाहुः अपशवो वायेते यदजावयश्चारण्याश्च एते वै सर्वे पशवः यद्गव्या इति गव्यान् पशूनुत्तमे हन्नालभते तेनैवोभयान् पशूनवरुन्धे प्राजापत्या भवन्ति अनभिजितस्याभिजित्यै सौरीर्नवश्वेतावशा
अनुबंध्या भवन्ति अन्तत एव ब्रह्मवर्चसमवरुन्धे सोमायस्वराज्ञेनो वाहावनड्वाहाविति द्वन्दिनः पशूना लभते अहोरात्राणामभिजित्यै पशुभिर्वा एष व्युध्यते यो अश्वमेधेन यजते चगलं कल्माषं किकिदीविं विदीगयमिति त्वाष्ट्रान् पशूना लभते पशुभिरेवात्मा नगुं समर्धयति ऋतुभिर्वा एष व्युध्यते यो अश्वमेधेन यजते विषङ्गास्त्रयो वा सन्ता इत्युतुपशूना लभते ऋतुभिरेवात्मा नगुं समर्धयति आवा एष पशुभ्यो वृष्यते यो अश्वमेधेन यजते पर्यग्निकृता उत्सृजन्त्यना आव्रस्काया प्रजापतिरकामयत महानन्नादस्यामिति स एतावश्वमेधे महिमानावपश्यत् तावगृह्णीता ततो वै स महानन्नादोऽभवत् यः कामयेत महानन्नादस्यामिति स एतावश्वमेधे महिमानो गृह्णीता महानेवान्नादो भवति यजमानदेवत्या वै वपा राजा महिमा यद्वपां महिम्नो भयतः परियजति यजमानमेव राज्येनो भयतः परिगृह्णाति पुरस्तात् स्वाहाकारा वा अन्ये देवाः उपरिष्टात् स्वाहाकारा अन्ये देवा एतेष्व एव मेध्य उभयेव रुध्यन्ते यद्वपां महिम्नो भयतः परियजति तानेवोभया अन्प्रीणाति वैश्वदेवो वा अश्वः तैयत्प्राजापत्यं कुर्यात् या देवता अपि भागाः ता भागधेये न व्यर्धयेत् देवता आभ्यः समदं दध्यात् स्थेगान्दग्ष्ट्रा आभ्यां मण्डूकाञ्जम्भ्येभिरिति आज्यमवदानं कृत्वा प्रतिसङ्ख्यायमाहुतिर्जुहोति या एव देवता अपि भागाः ता भागधेये न समर्धयति न देवता आभ्यः समदं दधाति चतुर्दशैताननुवाकाञ्जुहोत्यनन्तरित्यै प्रयासाय स्वाहेति पञ्चदशं पञ्चदश वा अर्धमासस्य रात्रयः अर्धमासः संवत्सर आप्यते देवासुराः संयत्ता आसन् ते ब्रुवन्नग्नयस्विष्टकृतः अश्वस्य मेध्यस्य वयमुद्धारमुद्धरामहे अथैतानभिभवामेति ते लोहितमुदहरन्ता ततो देवा अभवन् परासुराः यत्सृष्टकृद्भ्यो लोहितञ्जुहोति भ्रातुर्व्याभिभूत्यै भवत्यात्मना परा अस्य भ्रातुर्व्यो भवति गोमृगकण्ठेन प्रथमा माहुतिञ्जुहोति पशवो वै गोमृगः रुद्रो अग्निस्विष्टकृत् रुद्रादेव पशूनन्तर्दधाति अथो यत्रैषाहुतिर्हूयते न तत्र रुद्रपशूनभिमन्यते अश्वशफेन द्वितीयामाहुतिञ्जुहोति पशवो वा एकशफं रुद्रो अग्निस्विष्टकृत् रुद्रादेव पशूनन्तर्दधाति अथो यत्रैषाहुतिर्हूयते न तत्र रुद्रपशूनभिमन्यते अयस्मयेन कमण्डलुना तृतीयाम् आहुतिञ्जुहोत्या यास्यो वै प्रजाः रुद्रो अग्निस्विष्टकृत् रुद्रादेव प्रजा अन्तर्दधाति अथो यत्रैषाहुतिर्हूयते न तत्र रुद्रप्रजा अभिमन्यते अश्वस्य वा आलब्धस्य मेद उदक्रामते तदश्वस्तोमीयमभवत्
यदश्वस्तोमीयञ्जुहोति समेधमेवैनमालभते आज्येन जुहोति मेधो वा आज्यम् मेधो अश्वस्तोमीयम् मेधेनैवास्मिन्मेधं दधाति षट्त्रिगुंशतं जुहोति षट्त्रिगुंशदक्षरा बृहति बार्हता पशवः सा पशूनां मात्रा पशूनेव मात्रया समर्थयति तायत् भूयसीर्वा कनीयसीर्वा जुहुयात् पशून्मात्रया व्यर्थयेत् षट्त्रिगुंशतं जुहोति षट्त्रिगुंशदक्षरा बृहति बार्हताः पशवः सा पशूनां मात्रा पशूनेव मात्रया समर्थयति अश्वस्तोमीयगुं हुत्वा द्विपदा जुहोति द्विपाद्वै पुरुषो द्विप्रतिष्ठः तदेनं प्रतिष्ठया समर्थयति तदाहुः अश्वस्तोमीयं पूर्वगुं होतव्यां द्विपदाम् इति अश्वो वा अश्वस्तोमीयं पुरुषो द्विपदा आह अश्वस्तोमीयगुं हुत्वा द्विपदा जुहोति तस्माद्विपाच्चतुष्पादमत्ति अथो द्विपद्येव चतुष्पदः प्रतिष्ठापयति द्विपदाहुत्वा नान्यामुत्तरामाहुतिञ्जुहुयात् यदन्यामुत्तरामाहुतिञ्जुहुयात् प्रप्रतिष्ठाया अश्च वेता द्विपदा अन्ततो जुहोति प्रतिष्ठित्यै प्रजापतिरश्वमेधमसृजता सोऽस्मात् सृष्टोपा आक्रामत् तञ्यज्ञक्रतुभिरन्वै इच्छत् तञ्यज्ञक्रतुभिर्नान्वविन्दत् तमिष्टिभिरन्वै इच्छत् तमिष्टिभिरन्वविन्दत् तदिष्टीनामिष्टित्वम् यत्संवत्सरमिष्टिभिर्यजते अश्वमेव तदन्विच्छति सावित्र्यो भवन्ति इयं वै सविता यो वा अस्यान्नश्यति यो निलयते अस्यां वावतं विन्दन्ति न वा इमां कश्चनेत्याहुः तिर्यङ्नोर्ध्वोत्येतुमर्हतीति यत्सावित्र्यो भवन्ति सवितृप्रसूत एवैनमिच्छति ईश्वरो वा अश्वप्रमुक्तः परां परावतं गन्तो यत्सायं धृतिर्जुहोति अश्वस्य यत्यै धृत्यै यत्प्रातरिष्ठिभिर्यजते अश्वमेव तदन्विच्छति यत्सायं धृतिर्जुहोति अश्वस्यैव यत्यै धृत्यै तस्मात् सायं प्रजाः क्षेम्या भवन्ति यत्प्रातरिष्ठिभिर्यजते अश्वमेव तदन्विच्छति तस्माद्दिवा नष्टैष एति यत्प्रातरिष्ठिभिर्यजते सायं धृतिर्जुहोति अहोरात्राभ्यामेवैनमन्विच्छति अतो अहोरात्राभ्यामेवास्मै योगक्षेमं कल्पयति अपवाये तस्माच्छ्रीराष्ट्रं क्रामति यो अश्वमेधेन यजते ब्राह्मणो वीणा गाथिनौ गायतः श्रियावाये तद्रूपं यद्वीणा श्रियमेवास्मिन् तद्धत्तः यदा खलु वै पुरुषश्रियमश्नुते वीणा अस्मि वाद्यते तदाहुः यदुभौ ब्राह्मणौ गायेताम् प्रभृगं शुकास्माच्छ्री स्यात् न वै ब्राह्मणे श्रीरमत इति ब्राह्मणोऽन्यो गायेत् राजन्योऽन्यः ब्रह्म वै ब्राह्मणः क्षत्रगुं राजन्यः तथा हास्य ब्रह्मणा च क्षत्रेण चोभयत श्रीपरिगृहीता भवति तदाहुः यदुभौ दिवा गायेताम् अपा अस्माद्राष्ट्रं क्रामेत् न वै ब्राह्मणे राष्ट्रगुं रमत इति यदा खलु वै राजा कामयते अथ ब्राह्मणं जिनाति
दिवा आब्राह्मणो गायेत् नक्तगुं राजन्यः ब्रह्मणो वै रूपमहः क्षत्रस्य रात्रिः तथा हास्य ब्रह्मणा च क्षत्रेण चोभयतो राष्ट्रम् परिगृहीतं भवति इत्यददा इत्ययजथा इत्यपच इति ब्राह्मणो गायेत् इष्टापूर्तं वै ब्राह्मणस्य इष्टापूर्ते नैवै नगुंस समर्थयति इत्यजिना इत्ययुध्यता इत्यमुगुं सङ्ग्राममहन्निति राजन्यः युद्धं वै राजन्यस्य युद्धे नैवै नगुंस समर्थयति अक्लृप्ता वा एतस्यर्तव इत्याहुः यो अश्वमेधेन यजत इति तिस्रो अन्यो गायति तिस्रो अन्यः षट् सम्पद्यन्ते षड्वा ऋतवः ऋतूनेवास्मै कल्पयतः ताभ्यागुं सग्स्थायाम् अनो युक्ते च शते च ददाति शताय पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति सर्वेषु वायेषु लोकेषु मृत्युवोन्वायत्ताः तेभ्यो यदाहुतिर्न जुहुयात् लोके लोके येन मृत्युर्विन्देत् मृत्यवे स्वाहा मृत्यवे स्वाहेत्यभिपूर्वमाहुतिर्जुहोति लोकान् लोका देव मृत्युमवयजते नैनल्लोके लोके मृत्युर्विन्दति यदमुष्मै स्वाहामुष्मै स्वाहेति जुह्वत्सञ्चक्षीता बहुं मृत्युममित्रं कुर्वीता मृत्यवे स्वाहेत्येकस्मायेवैका अञ्जुहुयात् एको वा अमुष्मिल्लोके मृत्युः अशनया मृत्युरेव तमेवामुष्मिल्लोके वयजते भ्रूणहत्यायै स्वाहेत्यवभृत आहुतिञ्जुहोति भ्रूणहत्यामेवावयजते तदाहुः यद्भ्रूणहत्या पात्र्याथा कस्माद्यज्ञेऽपि क्रियत इति अमृत्युर्वा अन्यो भ्रूणहत्याया इत्याहुः भ्रूणहत्या वाव मृत्युरिति यद्भ्रूणहत्यायै स्वाहेत्यवभृत आहुतिञ्जुहोति मृत्युमेवाहुत्या तर्पयित्वा परिपाणं कृत्वा भ्रूणघ्ने भेषजं करोति एतागुं हवै मुण्डिभ औदन्यवः भ्रूणहत्यायै प्रायश्चित्तिं विदां चकारा यो हास्यापि प्रजायां ब्राह्मणगुं हन्ति सर्वस्मै तस्मै भेषजं करोति जुम्बकाय स्वाहेत्यवभृत उत्तमामाहुतिञ्जुहोति वरुणो वै जुम्बकः अन्तत एव वरुणमवयजते खलतेर्विक्लिधस्य शुक्लस्य पिङ्गाक्षस्य मूर्धञ्जुहोति एतद्वै वरुणस्य रूपं रूपेणैव वरुणमवयजते वारुणो वा अश्वः तन्देवतया व्यर्धयति यत्प्राजापत्यं करोति नमो राज्ञे नमो वरुणायेत्याह वारुणो वा अश्वः स्वयैवैनं देवतया समर्थयति नमोऽश्वाय नमः प्रजापतय इत्याह प्राजापत्यो वा अश्वः स्वयैवैनं देवतया समर्थयति नमोऽधिपतय इत्याह धर्मो वा अधिपतिः धर्ममेवावरुन्धे अधिपतिरस्यधिपतिं मा कुर्वधिपतिरहं प्रजानाम् भूयासमित्याह अधिपतिमेवैनगुं समानानां करोति मां देहि मयि देहीत्याह आशिषमेवैतामाशास्ते उपाकृताय स्वाहेत्युपाकृते जुहोति आलब्धाय स्वाहेति नियुक्ते जुहोति हुताय स्वाहेति हुते जुहोति येषाल्लोकानामभिजित्यै
प्रवा येष येभ्यो लोकेभ्यश्चवते यो अश्वमेधेन यजते आग्नेयमै इन्द्राग्नमा अश्विनम् तान् पशूनालभते प्रतिष्ठित्यै यदा अग्नेयो भवति अग्निः सर्वा देवताः देवता एवा वरुन्धे ब्रह्मवा अग्निः क्षत्रमिन्द्रः यदै इन्द्राग्नो भवति ब्रह्मक्षत्रे एवा वरुन्धे यदा अश्विनो भवति आशिषामवरुध्यै त्रयो भवन्ति त्रय इमे लोकाः येष्वेव लोकेषु प्रतितिष्ठति अग्नये गुं होमु चेष्टा कपाल इति दशहविषमिष्टिन्निर्वपति दशा अक्षरा विराट अन्नं विराट विराजैवान्नाद्यमवरुन्धे अग्नेर्मन्वे प्रथमस्य प्रचेतस इति याज्यानुवाक्या भवन्ति सर्वत्वाया यद्यश्वमुपतपन् द्विन्देत् आग्नेयमष्टाकपालन्निर्वपेत् सौम्यं चरुं सावित्रमष्टाकपालं यदा अग्नेयो भवति अग्निः सर्वा देवताः देवताभिरेवैनं भिषज्यति यत्सौम्यो भवति सोमो वा ओषधीनागुं राजा याभ्य एवैनं विन्दति ताभिरेवैनं भिषज्यति यत्सावित्रो भवति सवितृप्रसूत एवैनं भिषज्यति एताभिरेवैनं देवताभिर्भिषज्यति अगदो हैव भवति पौष्णं चरुन्निर्वपेत् यदि श्लोणः स्यात् पूषा वै श्लोण्यस्य भिषक् स एवैनं भिषज्यति अश्लोणो हैव भवति रौद्रं चरुन्निर्वपेत् यदि महती देवताभिमन्येत एतद्देवत्यो वा अश्वः स्वयैवैनं देवतया भिषज्यति अगदो हैव भवति वैश्वानरं द्वादशकपालन्निर्वपेन् मृगाखरे यदि नागच्छेत् यं वा अग्निर्वै ईश्वानरः इयमेवैनमर्चिभ्याम् परिरोधमानयति आहैव सुत्यमहर्गच्छति यद्यधीयात् अग्नयेगुं होमुचेष्टाकपालः सौर्यं पयः आयव्य आज्यभागः यजमानो वा अश्वः अगुंहसा वा एष गृहीतः यस्याश्वो मेधाय प्रोक्षितोऽध्येति यदगुं होमुचे निर्वपति अगुंहस एव तेन मुच्यते यजमानो वा अश्वः रेतसा वा एष व्युध्यते यस्याश्वो मेधाय प्रोक्षितोऽध्येति सौर्यगुं रेतः यत्सौर्यं पयो भवति रेतसैवैनगुंससमर्धयति यजमानो वा अश्वः गर्भैर्वा एष व्युध्यते यस्याश्वो मेधाय प्रोक्षितोऽध्येति वायव्या गर्भाः यद्वायव्य आज्यभागो भवति गर्भैरेवैनगुंससमर्धयति अथो यस्यैषाश्वमेधे प्रायश्चित्ति क्रियते इष्टावसीयान्भवति तदाहुः द्वादश ब्रह्मोदनान् सग्स्थिते निर्वपेत् द्वादशभिर्वेष्टिभिर्यजेतेति यदष्टिभिर्यजेता उपनामुकयेनं यज्ञस्यात् पापी यागुंस्तु स्यात् आप्तानि वा एतस्य छन्दागुंसि य ईजानः तानि क एतावदाशु पुनः प्रयुञ्जीतेति सर्वा वै सग्गुस्थिते यज्ञे भागा आप्यते साप्ता भवति यातया आम्नी क्रूरीकृते बहिभवत्यरुष्कृता सा न पुनः प्रयुज्येत्याहुः द्वादशैव ब्रह्मोदनान् सग्स्थिते निर्वपेत् प्रजापतिर्वा ओदनः
यज्ञ प्रजापतिः उपनामुकयेनं यज्ञो भवति न पापीयान् भवति द्वादश भवन्ति द्वादश मासा असंवत्सरः संवत्सर एव प्रतितिष्ठति एष वै विभूर्नाम यज्ञः सर्वगुं हवै तत्र विभु भवति यत्र इतेन यज्ञेन यजन्ते एष वै प्रभूर्नाम यज्ञः सर्वगुं हवै तत्र प्रभु भवति यत्र इतेन यज्ञेन यजन्ते एष वा ऊर्जस्वान्नाम यज्ञः सर्वगुं हवै तत्रोर्जस्वद्भवति यत्र इतेन यज्ञेन यजन्ते एष वै पयस्वान्नाम यज्ञः सर्वगुं हवै तत्र पयस्वद्भवति यत्र इतेन यज्ञेन यजन्ते एष वै विधृतो नाम यज्ञः सर्वगुं हवै तत्र विधृतं भवति यत्र इतेन यज्ञेन यजन्ते एष वै व्यावृत्तो नाम यज्ञः सर्वगुं हवै तत्र व्यावृत्तं भवति यत्र इतेन यज्ञेन यजन्ते एष वै प्रतिष्ठितो नाम यज्ञः सर्वगुं हवै तत्र प्रतिष्ठितं भवति यत्र इतेन यज्ञेन यजन्ते एष वै तेजस्वी नाम यज्ञः सर्वगुं हवै तत्र तेजस्वी भवति यत्र इतेन यज्ञेन यजन्ते एष वै ब्रह्मवर्चसी नाम यज्ञः आह वै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते यत्र इतेन यज्ञेन यजन्ते एष वा अतिव्याधी नाम यज्ञः आह वै तत्र राजन्योऽतिव्याधी जायते यत्र इतेन यज्ञेन यजन्ते एष वै दीर्घो नाम यज्ञः दीर्घायुषो ह वै तत्र मनुष्या भवन्ति यत्र इतेन यज्ञेन यजन्ते एष वै क्लृप्तो नाम यज्ञः कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्र इतेन यज्ञेन यजन्ते तार्प्येणाश्वगुं संज्ञपयन्ति यज्ञो वै तार्प्यं यज्ञेनैवैनगुं समर्थयन्ति यामेन साम्ना अप्रस्तोतानुपतिष्ठते यमलोकमेवैनं गमयति तार्प्ये च कृत्यधिवासे चाश्वगुं संज्ञपयन्ति एतद्वै पशूनागुं रूपं रूपेणैव पशूनवरुन्धे हिरण्यकशिपु भवति तेजसो वरुध्यै रुक्मो भवति सुवर्गस्य लोकस्यानुख्यात्यै अश्वो भवति प्रजापतेराप्त्यै अस्य वै लोकस्य रूपं तार्प्यम् अन्तरिक्षस्य कृत्यधिवासः दिवो हिरण्यकशिपु आदित्यस्य रुक्मः प्रजापतेरश्वः इममेव लोकं तार्प्येण आप्नोति अन्तरिक्षं कृत्यधिवासेन दिवगुं हिरण्यकशिपुना आदित्यगुं रुक्मेण अश्वेनैव मेध्येन प्रजापते सायुज्यगुं स लोकतामाप्नोति एतासामेव देवता नागुं सायुज्यं साष्टितागुं समानलोकतामाप्नोति यो अश्वमेधेन यजते य उचैनमेवं वेदा आदित्याश्चाङ्गिरसश्च सुवर्गे लोके स्पर्धन्ता तेऽङ्गिरस आदित्येभ्यः अमुमादित्यमश्वगुश्वेतं भूतं दक्षिणामनयन् ते एब्रुवन् यन्नो ने एष्टा सवर्यो भूदिति तस्मादश्वगुं सवर्येत्याह्वयन्ति तस्माद्यज्ञे वरो दीयते यत्प्रजापतिरालब्धोऽश्वो भवत् तस्मादश्वो नामा यच्व यदरुरासीत् तस्मादर्वा नाम यत्सद्यो वाजान् समजयत्
तस्मात् वाजी नामा यदसुराणां लोकाना दत्ता तस्मादादित्यो नामा अग्निर्वा अश्वमेधस्य योनिरायतनम् सूर्योऽग्नेर्योनिरायतनम् यदश्वमेधे अग्नौचित्य उत्तर वेदिमुपवपति योनिमन्तमेवैनमायतनवन्तं करोति योनिमानायतनवान् भवति य एवं वेदा प्राणापानो वा येतौ देवानां यदर्काश्वमेधौ प्राणापानावेव वरुन्धे ओजो बलं वा एतौ देवानां यदर्काश्वमेधौ ओजो बलमेव वरुन्धे अग्निर्वा अश्वमेधस्य योनिरायतनम् सूर्योऽग्नेर्योनिरायतनम् यदश्वमेधे अग्नौचित्य उत्तर वेदिं चिनोति तावर्काश्वमेधौ अर्काश्वमेधावेवावरुन्धे अथो अर्काश्वमेधयोरेव प्रतिष्ठति प्रजापतिं वै देवाः पितरं पशुं भूतं मेधाया लभन्ता तमालभ्योपावसन् प्रातर्यष्टा अस्मः इति एकं वा एतद्देवानामहः यत्संवत्सरः तस्मादश्वः पुरस्तात् संवत्सर आलभ्यते यत्प्रजापतिरालब्धोऽश्वो भवत् तस्मादश्वः यत्सद्यो मेधो भवत् तस्मादश्वमेधः वेदुकोऽश्वमाशुं भवति य एवं वेदा यद्वै तत्प्रजापतिरालब्धोऽश्वो भवत् तस्मादश्वः प्रजापतेः पशूनामनुरूपतमः आस्य पुत्रप्रतिरूपो जायते य एवं वेदा सर्वाणि भूतानि संभृत्या लभते समेनं देवास्तेजसे ब्रह्मवर्चसाय भरन्ति यो अश्वमेधे न यजते य उचैनमेवं वेदा एतद्वैतद्देवा एतान् देवता पशुं भूतं मेधाया लभन्ता यज्ञमेव यज्ञेन यज्ञमयजन्त देवाः कामप्रं यज्ञमकुर्वता ते मृतत्वमकामयन्त ते मृतत्वमगच्छन् यो अश्वमेधेन यजते देवानामेवायनेनैति प्राजापत्येनैव यज्ञेन यजते कामप्रेण अपुनर्मारमेव गच्छति एतस्य वै रूपेण पुरस्तात् प्राजापत्यमृषभन्तु परं बहुरूपमालभते सर्वेभ्यः कामेभ्यः सर्वस्याप्त्यै सर्वस्यजित्यै सर्वमेव तेन आप्नोति सर्वञ्जयति यो अश्वमेधेन यजते य उचैनमेवं वेदा यो वा अश्वस्य मेध्यस्य लोमनी वेदा अश्वस्यैव मेध्यस्य लोमल्लोमं जुहोति अहोरात्रे वा अश्वस्य मेध्यस्य लोमनी यत्सायं प्रातर्जुहोति अश्वस्यैव मेध्यस्य लोमल्लोमं जुहोति एतदनुकृतिहस्म वै पुरा अश्वस्य मेध्यस्य लोमल्लोमं जुह्वति यो वा अश्वस्य मेध्यस्य पदे वेदा अश्वस्यैव मेध्यस्य पदे पदे जुहोति दर्शपूर्णमासौ वा अश्वस्य मेध्यस्य पदे यद्दर्शपूर्णमासौ यजते अश्वस्यैव मेध्यस्य पदे पदे जुहोति एतदनुकृतिहस्म वै पुरा अश्वस्य मेध्यस्य पदे पदे जुह्वति यो वा अश्वस्य मेध्यस्य विवर्तनं वेदा अश्वस्यैव मेध्यस्य विवर्तने विवर्तने जुहोति असौ वा आदित्योऽश्वः स आहवनीयमागच्छति तद्विवर्तते यदग्निहोत्रं जुहोति अश्वस्यैव मेध्यस्य विवर्तने विवर्तने जुहोति एतदनुकृतिहस्म वै पुरा अश्वस्य मेध्यस्य विवर्तने विवर्तने जुह्वति हरिः ॐ।
इति कृष्णयजुर्वेदीय तैत्रीय ब्राह्मणे तृतीय कांडे नवमोध्याय समाप्तः अश्वमेधे द्वितीय प्रपाटक समाप्तः। ओम श्री कृष्णार्पणमस्तु। यदक्षरपदभ्रष्टं मात्राहीनञ्च यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमा। ओम।